गुरुर्देवो हरिः ओम। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्द्यञ्च हिरण्य एन सवितारथेन देवो जाति भुवनानि पश्यन्। विद्युद्दामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसद्दस्ताभिरासेवितां हस्तैश्चक्रगदासिखेटविशिखांश्चापङ्गुडन्तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः। आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। साज्जञ्जवर्ति संयुक्तं वन्दिना योजितं मया। दीपं गृहाण देवेश त्रैलोक्यदिमिरापः। दीपं दर्शयामि। दीपानान्तरेण नैवेद्यं निवेदयामि। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्तनार्थे चन्दनं समर्पयामि। तथा च मङ्गलारार्तिकदीपं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रमावर, बाबा रमावर साई बाबा रमावर। शुद्ध भक्ती चंद्रभागा भाव पुंडलिक गागा, पुंडलिक गागा भाव पुंडलिक गागा। याहो याहो अवघे जन करू बाबांचे वंदन, साईंचे वंदन करू बाबांचे वंदन। घडू म्हणे बाबा साई धाव पाव माझे आई, पाव माझे आई, धाव पाव माझे आई। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्री क्रोधिनाम संवत्सरे दक्षिणायने हेमन्त ऋतौ पुष्यमासे शुक्लपक्षे शुभवासरे आदिवारे भानुवासरे शुभवासरे शुभनक्षत्रे शुभदिने नमः। ॐ जपाकुसुम सङ्काशं काश्यपेय महद्युतं तामोरिं सर्वपापघ्नं सर्वं। ॐ दिवाकरं श्री सूर्यनारायण भगवान की जय। ॐ सद्गुरु साईनाथ महाराज की जय।